शिवमहिम्ना स्तोत्रम्। महिम्नः पारं ते परमविदुषो यद्य सदृशी महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अतावार्चः सर्वः स्वमतिपरिणामावधि गृणन् ममाप्येष स्तोत्रे हर निरपवादः परिकारः अतीतः पन्तानं तव च महिमा वाग्मनसयो अतद्व्यावृत्या यं चकितमभिदत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्वीता वाचः परममृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यस्मिन् पुरमतन बुद्धिर्यवसिता तवैश्वर्यं यत्तज्जगदुदयरक्षा प्रलयकुत्र ईवस्तु व्यस्तं त्रिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरद रमणीं विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः किमीह किङ्कायः सकलु किमुपायस्त्रिभुवनं किमाधारो दाता सृजति किमुपादान इति च अतस्ते सर्वे त्वय्यनवसरदुस्तो हतधियः कृतकौर्यं काश्चित् मुकरयति मोहाय जगतः अजन्मानो लोकाः किमववय भवन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिर्नादृत्य भवति अनीशो वा कुर्यात् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवर संशेरत इमे त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रपन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्रा ऋजुकुटिल नानापतजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इवा महोच्चः खड्गाङ्गं परशुरजिनं भस्मफनिनः कपालं चेति यत् वरद तन्त्रोपकरणं सुरास्तां तामृद्धिं ददति तु भवद्रूपणि हितानं हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वद्ध्रुवमिदं परो द्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमतन तैर्विस्मित इव स्तुवन् जेह्नेमि त्वां न खलु ननु दृष्टा मुखरता तवैशर्वं यत्नादु यदुपरि विरिञ्चिर्हरिरधः परिञ्छेतुं यातावनिलमनलस्कन्दवपुषः ततो भक्तिश्रद्धा भरगुरुगुणभ्यां गिरिश यत्स्वयं तस्ते ताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादासाद्य त्रिभुवनं वैख्यातिकरं दशास्यो यद्दूहुणभृतरण कण्टुपरवशान् शिरः पद्मश्रोणीरचितचरणाम्बोरुह बलेह स्थिररायात् स्वद्भक्ते स्त्रीपुरहर विस्फूर्जितमिदम् अमुष्य तत्सेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदिदिवसतौ विक्रमयतः अलम्ब्यापाताले अप्यलसचलितङ्गुष्ठ शिरसि प्रतिष्ठा त्वयासीद् ध्रुवमुपचितो मुह्यति कलः यद्रुद्धिं सूत्रां नो वरद परमोच्चैरपि सतीम् अधश्चक्रे बाणः परिजन विधेय त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयोः न कस्याप्युन्नत्यै भवति शिरसत्वयवनतिः अकाण्ड ब्रह्माण्ड चय चकित देवासुर कृपा विधेयस्यासीत् यत्रिनयन विषं सह्यतवतः स कल्माषः कण्ठे तव न कुरुतेन श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गव्यसिननः असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिकः स पश्यन्नीश त्वामितरसुर साधारणमभूत् स्मरः स्मर्त्यात्मा न हि वशिषु पत्यः परिभवः महीपादाघातात् व्रजति सहसा संशय पदं पदं विष्णोर्भ्राम्यद् भुजपरिधरु
ग्रहगणं मुहुद्यौर्द्रौस्थं यात्यनिभृतजटाताटितटा जगद्राक्षायै त्वं नटसि ननु वामैव विभुता वियद्वापि तारागणगुणितफेनोद्रमरुचिः प्रवाहो वाराम्यः पृषतलदुदृष्टः शिरसि ते जगद्वीपाकारं जलदिवलयं तेन कृतमिति अनैनैवोन्येयं द्रुतमहिम दिव्यं तव वपुः रतः क्षोणीयं ता शतरुतिरगेन्द्रो धनुरतोरथाङ्गे चन्द्राकौ रथचरणपाणिः शर इति दिदक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः विधेयैः क्रीडन्त्यो न खलु परन्तन्त्राः प्रबुधियः हरिस्ते सहस्रं कमलबलिमादाय पदयोः यदे कोणे तस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषः त्रयाणां रक्षायै त्रिपुरहर जागर्ते जगतां क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां च कर्मं प्रध्वस्तं फलति पुरुषारदानं मृते अतः स्वां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनः क्रियादक्षो दक्षः क्रतुपरदीश स्तनुभृतां ऋषीणां मार्त्विज्यं शरणद सदस्याः सुरगणाः क्रतुभ्रंशस्वतः क्रतुफलविधानव्यसनिनः ध्रुवं कर्तुः श्रद्धा विदुरमभिचाराय हिमकाः प्रजानातं नाथ प्रसभमभिकं स्वां दुहितरङ्गतं रोहिद्भृतां रिरमयीषुर्मृत्यस्य वपुषा धनुष्पाणेर्यातं दिवमपि सपत्राकृतमन्त्र सन्तं तेद्यापि त्यजति न मृगव्याधरभसः स्वला वन्या शंसा धृतधनुषमह्नाय तृणवत्पुरः प्लुष्टं दृष्ट्वा पुरमतन पुष्पायुधमपि यदि श्रैणं देवी यमनिरतदेहार्धघटनात् अवैति त्वामद्दा बतवरद मुग्धा युवतयः श्मशाने स्वक्रीडा स्मरहर पिशाचाः सहचराः चिताभस्मालेपः सगपि नृकरोटी परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मृतीनां वरदपरं मङ्गलमसि मनः प्रत्यक्चित्ते सविधमविधायत्तमरुतः प्रह्यस्य द्रोमाणः प्रमदसलिलोत्सङ्गातिदृशः यदालोक्या ह्यादं ह्यदैव निमज्यामृतमये ददत्यन्तस्तस्त्वं किमपि यस्मिन्नस्तत् किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वामस्त्वं व्योमत्वमु धरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रति गिरणं विद्यस्तत्वं वयमिहतु यत्त्वं न भवसि त्रयीं तिस्रो वृत्तिस्त्रिभुवनमतो त्रीनपि सुरान् अकार दैवर्णैस्त्रिभिरविदधत् तीर्णाविकृति तुरीयं ते धाम ध्वनिभिरवरुन्दानमुनिभिः समस्तव्यस्तं त्वं शरणद गृणात्योमिति पदं भवः शर्वो रुद्रः पशुपरिरतोग्रः सह महान् तथा भीमशानाविति यद्विधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरप्रियायास्मै दाम्ने प्रणिहित नमस्योऽस्मि भवते नमो निदेष्टाय प्रियदवदविष्टाय च नमः नमः चोदिष्टाय स्मरहरमहिष्टाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्टाय च नमः नमः सर्वस्मै ते तदिदमति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तो भवाय नमो नमः प्रबलतमसे तत् संहारे हराय नमो नमः जनसुखकृते सत्वोन्द्रिकतो मृडाय नमो नमः परमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणतिचेतः क्लेशवश्यं त्वं चेदक्व च तव गुणसीमा लोङ्घनी शश्ववृद्धिम् इति चकितममन्दीकृत्य मां भक्तिरादाद्वरद चरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कञ्चलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशं पारं न याति असुरसुरमुनीन्द्रे रक्षितस्येन्दुमौले ग्रथितगुणमहिन्मो निर्गुणस्तेय शरवरस्य सकलगणवरिष्ठः पुष्पदान्त
कान्ताभिधानः रुचिरमलद्रुवृत्तैः स्तोत्रमेतच्चकार अहरहरणवद्यं दुर्जटेः स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तदा प्रचुरतर पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरन्नापारो मन्त्रो नास्ति तत्त्वं गुरोः परं दीक्षादानं तपस्तीर्थं ज्ञानं यागादिकाः क्रिया महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीं कुसुमदर्शनानां सर्वगन्धर्वराजः शशिधरवरमौले देवदेवस्य दासः स खलु निजमहिन्मो भ्रष्ट एवास्य रोषास्तवनविदमकार्ष्ये दिव्यदिव्यं महिन्नः सुरगुरुमभिपूज्य स्वर्गमोक्षैकहेतुं पठन्ति यदि मनुष्यः प्राज्वालिनार्चां चेताः व्रजति शिवसमीपं किन्नरैः स्तूयमानः स्तवनमिदममोघं पुष्पदन्तप्रणीतम् आसामाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहरि सर्वमीश्वरवर्णनम् इत्येषा वाग्मयी पूजा श्रीमच्चकरपादयोः अर्पिता तेन देवेश प्रियतां मे सदाशिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किलम्बिषहरेण हरिहरप्रियेण कण्ठस्थिनेन पठितेन समाहितेन सुप्रीणतो भवति भूतपतिर्